नमो नमः। अहम् अनिन्दिता साहा संस्कृतस्य छात्रा अस्मि। संस्कृत पठने मम बहु रुचिः वर्तते, परन्तु दुर्भाग्यवशात् संस्कृतेन वक्तुं न शक्तवती। केन उपायेन शुद्धरूपेण संस्कृतं वक्तुं पारयामि इति सर्वदा चिन्तितवती, परन्तु कथमहं ज्ञास्यामि उपायं न प्राप्तवती। ततः 20-अधिक-2000 वर्षे ऑगस्ट मासे संस्कृत संस्कृति इति विद्या प्रतिष्ठानस्य प्रारंभिक संस्कृतानुवाद वर्ग विषयं ज्ञातवती। अहम् आनंदेन संस्कृत संस्कृति विद्या प्रतिष्ठानेन आयोजिते 5 मासस्य प्रारंभिक संस्कृतानुवाद वर्गे उपस्थिता आसम्। सप्ताहे वारद्वयं कक्षा अभवत्। अस्माकं पठन पाठनम् अन्तर्जालिकया अभवत्। 5 मासेषु प्रायः 7 दिनानि अहम् अनुपस्थिता आसम्। तानि विहाय प्रायशः प्रतिकक्षाम् अहम् आगतवती। अस्माकं शिक्षिका अतीव सरलतया भाषया संस्कृतं पाठितवती। अव्ययशब्दयुगेन विशेषशब्दयुगेन च नूतनानि वाक्यानि गठनप्रक्रियां महोदया अस्मान् पाठितवती। अमित महोदयः वर्णानां लेखनप्रक्रियामपि अतीव सरलरूपेण दर्शितवान्। अत्र शुद्धरूपेण मन्त्रोच्चारणविधिमपि अहं ज्ञातवती। अधुना संस्कृतेन कथोपकथने मम कापि समस्या नास्ति। अतः याः छात्राः अधुनामपि संस्कृतभाषाया शुद्धरूपेण वक्तुं न शक्नुवन्ति, ते अवश्यमेव संस्कृतसंस्कृतिः इति विद्याप्रतिष्ठानम् आगच्छन्तु। प्रारम्भिकसंस्कृत